केचित् भयेन भजन्ति विनीतभावम्। मन्ये जनाः विभवलोभकृतप्रयत्नाः। केचिच्च साधुजनसंसदि कीर्तिलोभात्। सद्भाववान् जगति कोऽपि न साधुरस्ति। अयि संस्कृति प्रसारकाः विद्या विद्योतितान्तःकरणाः वार्तावली वीक्षकाः। वार्तावल्याः अभिनवाङ्केन सह पुनरपि समुपस्थितः अहं नारायण दत्तमिश्रः। साभिवादनमस्तु समेषां स्वागतम्। विद्यया विनीताः सदाचारेण च सदा सम्प्रेरकाः। अयि प्रियाः दर्शकाः, गवीषद्विवेदी अहं सादरं नमस्करोमि संस्कृतानुरागिणः सर्वान्। दर्शकाः विनीताः विद्या दीप्त्या च दीप्ताः भवन्ति ये ते तु नूनं भवन्ति प्रेरणाप्रदाः इति भवद्भिः अपि अनुभूतमेव स्यात्। सत्यं, स्वयं प्रेरितेभ्यः दीप्तिमद्भ्यः च प्रेरणान्तरस्य का स्याद् अपेक्षा। निःसंशयं दीपान्तरापेक्षा विरहि एव प्रेरकमस्ति अस्मदीयम् अद्यतनं सुभाषितम्। न हि दीपान्तरापेक्षा यद्वत् दीपप्रकाशने बोधस्यात्मस्वरूपत्वान्न बोधोऽन्यस्तथेष्यते। जिस प्रकार दीपक को प्रकाशित करने के लिए किसी अन्य दीपक की अपेक्षा नहीं होती, उसी प्रकार आत्मस्वरूप का बोध होने के कारण किसी अन्य बोध की अपेक्षा नहीं होती। Just as a lamp does not require any other lamp to light it, similarly, there is no need for any other realization if the true nature of the self is realized. शोभनम् आत्मदीपो भव इत्यादि सूक्तयः अपि आत्मनि दीपत्वम् आसादयितुं प्रेरयन्ति। अवश्यम्। अस्मदीया प्रवाहि वार्ता प्रस्तुतिः अपि विविधवार्ता द्वारा सकलं संसारम् उद्भासयति। अतः विना विलम्बं प्रवाहि वार्ताभिः वार्ता जगतः समुद्भासं प्राप्नुमः। प्रधानमन्त्री नरेन्द्र मोदी रशिया देशस्य कज़ान् नगरे ब्रिक्स इत्येतस्य 16 संख्याके शिखर सम्मेलने सम्मिलितः जातः। ब्रिक्स शिखर सम्मेलनम् अत्यन्तं प्रासङ्गिकम् उपयोगि च प्रतिपादितवान् प्रधानमन्त्री मोदी। जर्मनी देशस्य शासनाध्यक्षः ओलाफ शोल्ज इत्यसौ सप्तमे IGC इति अन्तःप्राशासनिक परामर्शकार्यक्रमे सहभागम् अकरोत्। देशयोः मिथः विविधसहमतिपत्राणि हस्ताक्षरितं गतानि। राष्ट्रपति पदासीना द्रौपदी मुर्मु छत्तीसगढ़ राज्यस्य द्विदिवसीय यात्रावसरे रायपुर स्थितस्य अखिल भारतीय आयुर्विज्ञान संस्थानस्य, राष्ट्रीय प्रौद्योगिकी संस्थानस्य, भारतीय प्रौद्योगिकी संस्थानस्य अन्यासां च संस्थानां दीक्षान्त समारोहादिषु सहभागितां कृतवती। महाराष्ट्र झारखंड राज्ययोः आगामि विधानसभा निर्वाचनमालक्ष्य यथापथं नामाङ्कनादिप्रक्रियाः तत्र तत्र जायमानाः। निर्वाचनमुद्दिश्य विधानसभासनानां संख्या संविभाजनविषये अपि क्षेत्रीयैः अन्यैः च दलैः ससङ्घर्षं सहमतिः जायमाना एव। दिल्ल्यां वायुप्रदूषणस्तरः अनुदिनं वर्धमानः परिलक्षितः। अनेकेषु क्षेत्रेषु AQI इति वायुप्रदूषणसूचकाङ्कः 300 स्तरात् अपि अधिकः अङ्कितं गतः। उत्तर प्रदेशस्य मथुरा स्थिते परखमग्रामे राष्ट्रीय स्वयंसेवक संघस्य अखिल भारतीय कार्यकारी मंडलीय उपवेशने विविधेषु राष्ट्रीय प्रकरणेषु चर्चा अनुष्ठिता। संघटनात्मक प्रगतेः मूल्यांकनं कर्तुं संघस्य प्रमुखं मोहन भागवतं समेत्य अन्य पदाधिकारिणः अपि उपस्थिताः अभवन्। इस्रायेल देशेन ईरान देशविरुद्धं प्रत्युत्तरपरम् आक्रमणं विहितमस्ति। ईरान देशस्य तेहरान, खुजेस्तान, इलम् इत्येतेषु प्रान्तेषु चरणत्रये वायवीय युद्धकविमानैः इस्रायेल देशेन विहितम् आक्रमणम्। इस्रायेल देशेन तावत् सघोषमुक्तं प्रत्युत्तरपरम् आक्रमणमस्ति अस्मदीयाधिकारः इति। कर्णाटक राज्यस्य उडुपी नगर्याम् 51तमम् अखिल भारतीय प्राच्य विद्या सम्मेलनम् आयोजितं गतं। देशस्य विविधेभ्यः भागेभ्यः विज्ञाः अनुसन्धातारः च अत्र सहभागमकुर्वन्। अस्मिन् अवसरे सांस्कृतिककार्यक्रमाः अपि आयोजितं गताः। सप्रवाहं श्रुताः भवद्भिः प्रवाहि वार्ताः। साम्प्रतं वृत्तप्रस्तुतेः आगतः अस्ति क्रमः। एतस्मिन् च क्रमे वृत्तं हि साक्षात् संस्कृतप्रसारकं प्रसारयितुं सिद्धाः वयम्। दर्शकाः,
देशे विदेशेषु च संस्कृतसेवाकर्मणि रताः सन्ति अनेके संस्कृतानुरागिणः। तेषु एव संस्कृतानुरागिषु अग्रत्वं भजमानाः सन्ति संयुक्तराज्यामेरिकादेशे ये तेषां संस्कृतप्रसारार्थं योजनादिकम् अवगन्तुं पश्यामः। वृत्तं हि एतत्। संस्कृत भाषा या हि अनुदिनं लोकप्रिया जायमाना अस्ति, यतः देशे किंवा विदेशेषु एतदर्थम् अनेके संस्कृतप्रेमिणः कार्यकर्तारः वा प्रयतमानाः सन्ति। संस्कृतप्रचाराय यद्यपि सन्ति बह्व्यः संस्थाः संघटनानि वा, परं तेषु संस्कृतभारती संघटनम् अस्ति कनिष्ठिकाधिष्ठितम्। भारतेन सह विदेशेषु एतत् संघटनं संस्कृतप्रचाराय विविधप्रकल्पान् सञ्चालयति। संस्कृतभारत्याः कार्यं विश्वे भारतं विहाय 25 देशेषु अस्ति। तत्र भारतात् बहिः सर्वाधिकं कार्यम् अमेरिकादेशे वर्तते। सर्वेषु खण्डेषु महादेशेषु दक्षिण अमेरिकां विहाय 5 महादेशेषु अपि संस्कृतभारत्याः कार्यं प्रचलति। विशेषतः अरब देशेषु इंडोनेशिया इति देशे यत्र आधिक्येन महम्मदीयानां जनसंख्या वर्तते, तेषु देशेषु अपि संस्कृतभारत्याः कार्यं प्रवर्तते। अनतिचिरम् एव संयुक्तराज्यामेरिकादेशे संस्कृतभारत्याः कार्यकर्तॄणां विशिष्टा त्रिदिवसीया गोष्ठी सम्पन्ना। विभिन्नक्षेत्रेषु कार्यरताः परं संस्कृताय सेवाभाविनः 50 कार्यकर्तारः अत्र सम्मिलिताः अभवन्। गोष्ठ्याम् एतस्यां प्रायः 10 महिला कार्यकर्त्र्यः अपि सोत्साहं भागं गृहीतवत्यः। संस्कृतं सर्वत्र संस्कृतं सर्वेषाम् इति ध्येयं स्वीकृत्य विश्वे सर्वत्र वयं संस्कृतभारती कार्यकर्तारः कार्यं कुर्मः। अत्र विशिष्य अमेरिकादेशे कार्यं प्रायेण 30 वर्षेभ्यः पूर्वं यत् आरब्धम्, इदानीं 50 केन्द्रेषु सम्यक्तया प्रवर्तमानमस्ति। इदानीम् अस्माकं केन्द्राणि अतिरिच्य राष्ट्रीयस्तरे 12 कार्यविभागाः अपि सन्ति। केन्द्रसंयोजकाः, राष्ट्रविभागसञ्चालकाः, प्रमुखाः अपि सर्वे अपि अत्र आगत्य 50 कार्यकर्तारः कालिफोर्निया राज्ये वार्षिकमेलनं वयं कुर्मः। एतस्यां गोष्ठ्यां संयुक्तराज्यामेरिकादेशे कृतानां कार्याणां समीक्षा, संस्कृतकार्यवर्धनाय च योजना अभवत्। भारतदेशात् संस्कृतभारत्याः अखिलभारतीयः सम्पर्कप्रमुखः श्रीशदेवपूजारिवर्यः गोष्ठ्यां सहभागं कर्तुं तत्र प्राप्तवान् आसीत्। अवधेयं यत् संस्कृतभारती संघटनस्य कार्यकर्तारः निस्वार्थभावेन संस्कृतभाषां लोकभाषां कर्तुं सर्वत्र च भारतीयसंस्कृतेः मूलरूपं प्रसारयितुं कार्यं कुर्वन्ति। संस्कृतसम्भाषणशिबिरैः, भाषाबोधनवर्गैः किञ्च मेधाशिबिरैः प्रमुखतया संस्कृतकार्यम् एतेन सङ्घटनेन विधीयते। तत्रैव कार्यकर्तारः गोष्ठीसमये संस्कृतगीतानि, स्तोत्राणि गीतवन्तः, अथ संस्कृतोद्घोषान् अपि कृतवन्तः। भाषा संस्कृतभाषा, भारतीयस्य भाषा संस्कृतभाषा, अमेरिकादेशस्य भाषा संस्कृतभाषा। लोके संस्कृतभाषा प्रसाराय कृतसङ्कल्पाः एते कार्यकर्तारः सर्वान् अपि प्रेरयन्ति। संस्कृताय कृता संस्कृता योजना सफला स्यात्, जयताच्च संस्कृतम् अधिविश्वम् इति भवेयुः प्रत्येकं भाषाप्रेमिणः भावनाः। गवीश द्विवेदी विहितं वार्तावलीवृत्तं डीडी न्यूज़। सम्यक् जीवति संस्कृतं सर्वत्र, अथ जीवनीयं हि इतोपि एतत् प्रतिदिशम् अस्माभिः। आम्,
संस्कृताचार्याः अपि एतदर्थं नाम संस्कृतप्रसाराय अहर्निशं सेवमानाः सन्ति। केन्द्रीय संस्कृत विश्वविद्यालयस्य प्रयागराज परिसरीयः निदेशकवर्यः अपि एतस्मिन्नेव क्रमे अग्रणी अस्ति। आयन्तु एतेन विदुषा सह दृश्याङ्कितं संवादम् अवलोकयामः तृतीयप्रभागीये संवादक्रमे। वार्तावल्याम् अहं भवतः हार्दं स्वागतं करोमि। अत्र भवान् वस्तुतः तत्र व्याकरणधुरीणत्वं भजते इति सर्वे जानन्ति एव। अतः तत्र भाषाविज्ञानप्रियत्वमपि भवति अस्ति। अहं ज्ञातुकामः यत् कथमिव अस्ति, केवलम् अधिकारसूत्राणां प्रवृत्तिः तत्र भवितुमर्हति अथवा तत्र 01 इति यद्भवति संख्यामाहात्म्यं, किमपि विशिष्टं तथ्यम् इतोपि यद्द्वारा नाम येपि संस्कृतज्ञाः सन्ति तेपि अधिकम् अवगच्छेयुः, अथ ये संस्कृतभाषाविज्ञानिनः सन्ति अथवा साक्षात् सङ्गणकभाषाविज्ञानिनः तेपि अधिकम् अवगच्छेयुः यत् एतदर्थम् उच्यते यत् संस्कृत सङ्गणकभाषाविज्ञानार्थम् अतीव उपयोगी इति। एवं संस्कृतं सङ्गणकं च इति विषयम् आदाय नैकानि क्षेत्राणि विचारणीयानि भवन्ति। एकं तु भवति भाषासम्बद्धं क्षेत्रं, सत्यं नेचुरल् लैंग्वेज प्रोसेसिंग् NLP। तत्र यस्याः कस्यापि भाषायाः कृते यत् सङ्गणकीयं कार्यं सम्पादनीयं तत्र संस्कृतशास्त्राणां विशेषेण भाषासम्बद्धानां शास्त्राणां यथा मीमांसा, न्यायशास्त्रं, व्याकरणशास्त्रम्, अत्र भाषासम्बद्धाः ये नियमाः सन्ति, भाषाविश्लेषणसम्बद्धाः ये नियमाः सन्ति, अपि च ये नियमाः अनुवादार्थमपि उपयोगिनः भवन्ति, अन्यविधभाषासम्बद्धकार्यार्थं च उपयोगिनः भवन्ति, तेषां नियमानाम् अन्यत्र प्रवृत्तिः कथं स्यात्। यतोहि यावत् कार्यं भाषाक्षेत्रे भारतीयानां दार्शनिकानां विशेषेण मीमांसकानां, नैयायिकानां, वैयाकरणानां च वर्तते, तावत् कार्यम् अन्यत्र न लभ्यते। अत्र द्विविधं कार्यं दृश्यते। एकं तु संस्कृतसापेक्षं, संस्कृतभाषासापेक्षम्, अपरं तावत् केवलं भाषासापेक्षं, न केवलं संस्कृतभाषासापेक्षं, भाषासापेक्षं। यथा अष्टाध्याय्यां बहवः नियमाः संस्कृतभाषासम्बद्धाः सन्ति, बहवश्च नियमाः सामान्यभाषाविशेषणदृष्ट्या उपयोगिनः भवन्ति। यथा कारकनियमाः, तर्हि सर्वत्र भाषायां कारकनियमाः उपयुक्ताः भवन्ति, किञ्च भाषायाः विश्लेषणं कथं कर्तुं शक्यते तत्र दृष्टिः, कया दृष्ट्या अस्माभिः भाषाविश्लेषणं कर्तुं शक्यते। तर्हि किं पाणिनीयदृष्ट्या अन्यासां भाषाणां विश्लेषणं भवितुम् अर्हति? यदि अर्हति चेत् तद्विश्लेषणं कियद् उपयोगी वर्तते? अनया दृष्ट्या एकः विचारः, अस्यां दिशि कार्यं करणीयं। वस्तुतः अत्र जनबलम् अधिकं नास्ति, अत्र जनाः प्रेरणीयाः। अत्र यतोहि प्रौद्योगिकी विषयः खलु, अपि च इदानीं यत्र यत्र उद्योगस्य अवसरः तत्र जनाः कार्यं कुर्वन्ति। एतत्तु वस्तुतः सेवायाः अवसरः, अतः अत्र प्रोत्साहनम् अपेक्षितम्। अपि च इदानीं यद्यपि AI द्वारा पुनश्च मशीन् ट्रान्स्लेशन् द्वारा अनुवादकार्याणि प्रवर्तन्ते, किञ्च एतस्य विकासक्रमेपि नियमाधारिता अनुवादव्यवस्थायाः अपि कदाचित् अपेक्षा भवेत्। पुनश्च AI द्वारा अथवा मशीन् ट्रान्स्लेशन् द्वारा कृतस्य अनुवादस्य मशीन् द्वारा पुनः परीक्षणार्थं, नियमपूर्वकं परीक्षणार्थं पुनरपि मध्ये किञ्चित् टूल् अपेक्षितं, यत्र AI कार्यं न करोति अपि तु नियमाः कार्याणि कुर्वन्ति। तद्दृष्ट्यापि अवसरः वर्तते। अतः अहं मन्ये अस्यां दिशि महान् अवसरः वर्तते। किञ्च संस्कृतज्ञाः अपि च सङ्गणकविदः, भाषाविज्ञानविदः अस्यां दिशि प्रेरणीयाः, अवसराः कल्पनीयाः। अतः इदं महत् क्षेत्रं वर्तते एकम्। अपरम् अष्टाध्याय्यां यद् सङ्गणकीयं तत्त्वं वर्तते तस्यां दिशि अपि नैके कार्याणि कुर्वन्ति। तत्तु एकं ग्रन्थसापेक्षं कार्यं, किञ्च महर्षेः
पाणिनेः या दृष्टिः सा दृष्टिः एतेभ्यः वर्षेभ्यः प्राक् पश्यतु कथम् आसीत्, कीदृशी सूक्ष्मीक्षिका तेषाम् आसीत्, तस्य सर्वस्यापि अत्र अनया दृष्ट्या परीक्षणं कर्तुं शक्यते। जनाः कुर्वाणाः अपि सन्ति। एकम् इदं क्षेत्रं, तत्र बहूनि तत्त्वानि तादृशानि वर्तन्ते यानि सङ्गणक विद्यायां नूतनानि सन्ति, किञ्च अष्टाध्याय्यां ते विषयाः प्राप्यन्ते। किञ्च तत्तु तेषां सूक्ष्मीक्षिकां द्रष्टुं विज्ञापयितुं लोकानां पुरस्ताद् आनेतुं तत्कार्यं भवति। किञ्च लोकोपकाराय मया यथा उक्तं नेचुरल् लैंग्वेज प्रोसेसिंग क्षेत्रे संस्कृतव्याकरणस्य अपि च अन्येषां भाषासम्बद्ध दर्शनानाम् अत्र उपयोगः कर्तुं शक्यते। आचार्य, अन्तिमः मम प्रश्नः, तावत् एतेषु दिवसेषु अन्तर्वैषयिकस्य नाम अध्ययनस्य तत्र प्रासङ्गिकता अधिका जायमाना अस्ति। नाम अध्यापनमपि तद्दिशा एव जायते, पाठ्यक्रमाणां तथा रचना अपि जायते। परन्तु मम प्रश्नः अस्ति यत् वस्तुतः अध्ययनपरम्परा तु प्रचाल्यते, अध्यापनपरम्परा अपि नाम शनैः इदानीं तत्र प्रचाल्यते एव। परन्तु यदा नियुक्तिः भवति, रिक्तिः भवति, विज्ञप्तिः वा भवति, तदानीम् एतेषां विषयाणां नाम अन्तर्वैषयिकविषयाणाम् अन्तर्वैषयिकं यद् अध्ययनम् अस्ति, शोधः अस्ति, तस्य प्रासङ्गिकता का इति साधारणः प्रश्नः भवति नियुक्तिक्रमे, विज्ञप्तिक्रमे। यदा भवन्तः साक्षात्कारादिकं गृह्णन्ति तदानीं नाम एवं तत्र अनुभवः स्यात् यत् वस्तुतः वेदस्य कश्चन अपेक्षितः अस्ति, तर्हि भवान् तु वेदविषये किमपि किञ्चिदेव अधीतवान्, भवान् तु किमपि अन्यत् कृतवान्, अवस्था इत्यस्य अध्ययनं कृतवान्, भवान् तथा योग्यः नास्ति। एतेषां विषयाणां समस्यानाम् एतासां कथं समाधानं भवान् तत्र भविष्ये तत्र वीक्षते? इदानीं तथा क्लेशाः न भवेयुः इति मम भाति। यथा IKS क्षेत्रे इदानीं बहवीषु संस्थासु इदानीम् IKS विषयः आरभ्यते। जनाः न सन्ति, प्रशिक्षिताः जनाः न सन्ति, अन्वेषणं जायमानम् अस्ति। अतः इदानीं IIT संस्थासु वा अन्यत्र विश्वविद्यालयेषु वा IKS विभागाः स्थाप्यन्ते, हिन्दू स्टडीज़ विभागाः स्थाप्यन्ते। अतः तेषु क्षेत्रेषु ये प्रशिक्षिताः वर्तन्ते, उपाधिमन्तः वर्तन्ते, तेषां तत्र विशेषेण गतिः भवति। अपि च संस्कृतक्षेत्रे तेषां कृते न केवलम् अर्हता अपि तु विशिष्टा अर्हता अस्ति इति प्रायेण कश्चन कालः इदानीम् आगतः वर्तते इति स्वीकरिष्यते इति मम मतिः वर्तते। अपि च अस्माभिरपि अस्माकं विश्वविद्यालयेष्वपि एवं अवधातव्यं यत् एतादृशाः ये विषयाः सन्ति तेषां ये अध्येतारः सन्ति तेषामपि अवसराः स्युः, तथा विज्ञप्तौ अपि लेखनीयं। यद् भवान् साहित्ये यदि अधीतिः वर्तते तेन सह यदि अन्तःशास्त्रीय अध्ययने भवतां प्रवृत्तिः वर्तते चेत् कश्चन किञ्चित् वैशिष्ट्यं भवतः वर्तते इति मन्तव्यम्। एवमेव शनैः कालः इदानीं नूतनशिक्षानीतिः, राष्ट्रीयशिक्षानीतिः या नूतना समागता, तेन कारणेन इदानीं विश्वविद्यालयेषु पाठ्यक्रमेषु परिवर्तनं जायमानम् अस्ति। अतः पूर्वं यदासीत् इदानीं च प्रचलति किञ्चित् शनैः तत्र परिवर्तनं भविष्यति इति अहं भावयामि। अपि च तत् परिवर्तनम् आनेतव्यम्। तस्मिन् क्षेत्रे अस्माभिः यथा भवता प्रश्नः कृतः, एतादृशाः प्रश्नाः अवश्यं करणीयाः। अपि च संस्थाभिरपि चिन्तनीयं यद् अस्माभिः नूतनाः पाठ्यक्रमाः आरभ्यन्ते तर्हि तेषां कृते सेवायाः अवसरोऽपि कल्पनीयः। सहैव युगपदेव येन ये अध्येतारः भवन्ति ते जानीयुः अस्माकम् इदं कार्यक्षेत्रं भवितुमर्हति। अतः तादृशानि स्थलानि, तादृशानि पदानि अपि रचनीयानि, अपि च तेषां कृते अवसराः कल्पनीयाः। इदानीम् अपि मम दृष्ट्या केचन एव अधीयानाः भवन्ति, किञ्च ये अधीत्य तत्र गच्छन्ति अवसराणां न्यूनता तु इदानीमपि नास्ति, किञ्च उपलब्धिरेव नास्ति। यदि वयम् इदानीं भारतीयज्ञानपरम्पराक्षेत्रे कश्चन सहायकः आचार्यः अपेक्षितः इति विज्ञापनं कुर्मः, जनाः न सन्ति। अतः इदानीं ये आगच्छन्ति तेषां झटिति अवसरस्तु भविष्यत्येव। बहुशः धन्यवादः आचार्य। भवता तत्र विशिष्य वार्तावली साक्षात्कारार्थं समयः कल्पितः। एतदर्थम् अहं वार्तावलीपक्षतः विशिष्य पुनरपि धन्यवाद वचांसि प्रकटयामि। नमस्करोमि च अत्र भवन्तं पुनरपि। नमस्कारः।
भारतीयविद्याः आधुनिकविषयैः सह कथं समाविष्टाः समावेशिताः च भवेयुः इति ज्ञातम् अस्माभिः अनेन संवादविशेषेण। पुनरपि धन्यवादाः आचार्याय। नूनं वार्तावल्याः प्रस्तुतिक्रमे तावत् अधुना समयः अस्ति सङ्गीतप्रस्तुतेः। एतदर्थमेव उपकल्पितः अस्ति संस्कृतसङ्गीतनिर्झरीक्रमः। यतः दीपावलीपर्व आसन्नम् अतः लक्ष्म्याः आराधनमेव उचितमत्र। दर्शकाः पश्यन्तु माधवी मधुकरस्वरेण गीतं स्तोत्रम् एतत्। सुमनसवन्दित सुन्दरि माधवी चन्द्रसहोदरि हेममयी मुनिगणमण्डित मोक्षप्रदायिनि मञ्जुलभाषिणि वेदनुते पंकजवासिनि देव सुपूजित सद्गुणवर्षिणि शान्तियुते जय जय हे मधुसूदन कामिनि आदिलक्ष्मी सदा पालय माम्। कलिकल्मषनाशिनि कामिनि वैदिकरूपिणि वेदमयि क्षीरसमुद्भव मङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणाश्रित पादयुते जय जय हे मधुसूदन कामिनि धान्यलक्ष्मी सदा पालय माम्। सुमधुरं स्तोत्रगानं। दर्शकाः, वार्तावल्याः अङ्कः तु अधुना अवसानवेलां सम्प्राप्तः अस्ति। भवतः सर्वान् वयम् एतदवसरे प्रार्थयामहे यत् वार्तावली कार्यक्रमविषये स्वीयाभिप्रायान् प्रतिस्पन्दनानि वा प्रदर्शितेषु सङ्केतस्थलेषु अवश्यं प्रेषयन्तु। यतः भवतां प्रतिस्पन्दनानि अस्माकं मनांसि स्पन्दयन्ति अथ नूतनं साधयितुम् अस्मान् प्रेरयन्ति अपि। प्रियाः दर्शकाः, स्वस्थैर्यभाव्यं भवद्भिः सर्वैः अपि इति निवेदयन्तः कालानुगुणम् अत्रैव विरमामः। प्रणामान् च विनिवेद्य यथाशीघ्रम् आयामः वयम्। धिमि धिमि धिम धिमि धिम धिमि धिम धिमि दुन्दुभिनाद सुपूर्णमये घुम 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 शङ्खनिनाद सुवाद्यनुते वेद पुराण इतिहास सुपूजित वैदिक मार्ग प्रदर्शयुते जय जय हे मधुसूदन कामिनि धनलक्ष्मी रूपेण पालय माम्। जय जय हे मधुसूदन कामिनि धनलक्ष्मी रूपेण